सर्वतः पाणिपादं तत्सर्वतः अखिशीरोमुखं सर्वतः स्मृतिमत् लोके सर्वं आवृत्य तिष्ठति सर्वेन्द्रिय गुण आभासं सर्वेन्द्रिय विवर्जितं आसक्तं सर्वभ्रूचैव निर्गुणं गुणभोक्तृच बहीयन्त च भूतानां अचरं चरमेव च सूक्ष्मत्वात् तदभिज्ञ दूरस्थं च अन्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृच तज्ज्ञ ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योति तमसः परम उच्यते ज्ञानज्ञ ज्ञानगम्यं हृदि सर्वस्य विष्ठितं पुरुषं प्रकृतिं पुरुषं चैव विधि अनादि उभौ अपि विकरांश्चं गुणांश्चैव विधि प्रकृतिसंभवान् कार्यकरणकर्तृत्वे हेतु प्रकृति उच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतु उच्यते पुरुषः प्रकृतिस्थैः भुक्ते प्रकृतिजान् गुणान् कारणं गुणसंगस्य सत् असत् जनिजन्मसु आब्रह्म भुवनात् लोकः पुनरावर्तिनः अर्जुन माम् उपेत्य तु कुन्तेय पुनर्जन्म न विद्यते प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूत पृथक् भावम् एकस्थम् अनुपश्यति तत् एव च विस्तरं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्तोऽपि कुन्तेय न करोति न लिप्यते सत्वं सुखे संजयन्ति रजकर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयतुत् प्रकाशं च प्रभूतिं च मोहमेव च पाण्डव न द्वष्टि संप्रवृतानि न निवृतानि कङ्क्षति उदासीनवत् आसीनः गुणैर्जो न विचाल्यते गुणा वर्तन्त इत्येव यः अवतिष्ठति न इङ्गते।